श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। 46வது ஸ்லோகம். அந்தரிக்ஷச்சராघोरा अन्तरिक्षचराघोरा अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः डाकिन्यश्च महाबलाः डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च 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 यक्षगन्धर्वराक्षसाः यक्षगन्धर्वराक्षसाः यक्षगन्धर्वराक्षसाः। अन्तरिक्षचराघोरा अन्तरिक्षचराघोरा அந்தரிக்ஷச்சராகோரா. இந்த இடத்துல விசர்க்கமாக சொல்லலாம், பகுவச்சனமாகவே. அந்தரிக்ஷச்சராகோராஹ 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 डाकिन्यश्च महाबलाः डाकिन्यश्च महाबलाः डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च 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 यक्षगन्धर्वराक्षसाः यक्षगन्धर्वराक्षसाः यक्षगन्धर्वराक्षसाः। अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः। अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः। अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः। अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः। अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः। ब्रह्मराक्षसवेतालाः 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 कूष्माण्डा भैरवादयः कूष्माण्डा भैरवादयः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य नश्यन्ति दर्शनात्तस्य। नश्यन्ति दर्शनात् तस्य। कवचे हृदि संस्थिते। कवचे हृदि संस्थिते। कवचे हृदि संस्थिते। ब्रह्मराक्षसवेतालाः। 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 कूष्माण्डा भैरवादयः। कूष्माण्डा भैरवादयः। कूष्माण्डा भैरवादयः। नश्यन्ति दर्शनात्तस्य। नश्यन्ति दर्शनात् तस्य। नश्यन्ति दर्शनात् तस्य। कवचे हृदि संस्थिते। कवचे हृदि संस्थिते। कवचे हृदि संस्थिते। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः। नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते। नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते। नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः। नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते। नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते। नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः। नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः। नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः। नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते। मानोन्नतिर्भवेद्राज्ञः। मानोन्नतिर्भवेत् राज्ञः। मानोन्नतिर्भवेत् राज्ञः। तेजोवृद्धिकरं परम्। तेजोवृद्धिकरं परम्। तेजोवृद्धिकरं परम्। यशसा वर्धते सोऽपि। यशसा वर्धते सोऽपि। यशसा वर्धते सोऽपि। कीर्तिमण्डितभूतले। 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 मानोन्नतिर्भवेद्राज्ञः। मानोन्नतिर्भवेत् राज्ञः। मानोन्नतिर्भवेत् राज्ञः। तेजोवृद्धिकरं परम्। तेजोवृद्धिकरं परम्। तेजोवृद्धिकरं परम्। यशसा वर्धते सोऽपि। यशसा वर्धते सोऽपि। यशसा वर्धते सोऽपि। कीर्तिमण्डितभूतले। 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 मानोन्नतिर्भवेद्राज्ञस्। तेजोवृद्धिकरं परम्। मानोन्नतिर्भवेत् राज्ञस्तेजो वृद्धिकरं परम्। मानोन्नतिर्भवेत् राज्ञस्तेजो वृद्धिकरं परम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरं परम्। मानोन्नतिर्भवेत् राज्ञस्तेजो वृद्धिकरं परम्। मानोन्नतिर्भवेत् राज्ञस्तेजो वृद्धिकरं परम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरं परम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। मानोन्नतिर्भवेत् राज्ञस्तेजो वृद्धिकरं परम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। मानोन्नतिर्भवेत् राज्ञस्तेजो वृद्धिकरं परम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। जपेत् सप्तशतीं चण्डीं। जपेत् सप्तशतीं। ओके ओके। जपेत् सप्तशतीं चण्डीं। जपेत् सप्तशतीं चण्डीं। कृत्वा तु कवचं पुरा। कृत्वा तु कवचं पुरा। कृत्वा तु कवचं पुरा। यावद्भूमण्डलं धत्ते। यावत् भूमण्डलं धत्ते। यावत् भूमण्डलं धत्ते। सशैलवनकाननं। नशैलवनकाननं। नशैलवनकाननं। जपेत् सप्तशतीं चण्डीं। जपेत् सप्तशतीं चण्डीं। जपेत् सप्तशतीं चण्डीं। कृत्वा तु कवचं पुरा। कृत्वा तु कवचं पुरा। कृत्वा तु कवचं पुरा। यावद्भूमण्डलं धत्ते। यावत् भूमण्डलं धत्ते। यावत् भूमण्डलं धत्ते। सशैलवनकाननं। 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 जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा। जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा। जपेत् சப்தசதீம் சண்டீம் அழுத்த வேண்டாம். சண்டீம் டகாரத்தை அழுத்த வேண்டாம். ஓ சண்டீம் வெறும் சண்டீம் சொன்னா ஓகே. ஆமா. ஜபேத் சப்தசதீம் சண்டீம் கிருத்வா து கவசம் புரா. ஜபேத் சப்தசதீம் சண்டீம் கிருத்வா து கவசம் புரா. யாவத் பூமண்டலம் தத்தே சசைலவனகானனம். யாவத் பூமண்டலம் தத்தே சசைலவனகானனம். யாவத் பூமண்டலம் தத்தே சசைலவனகானனம். ஜபேத் சப்தசதீம் சண்டீம் கிருத்வா து கவசம் புரா. யாவத் பூமண்டலம் தத்தே. தத்தே சசைலவனகானனம். ஜபேத் சப்தசதீம் சண்டீம் கிருத்வா து கவசம் புரா யாவத் பூமண்டலம் தத்தே சசைலவனகானனம். ஜபேத் சப்தசதீம் சண்டீம் கிருத்வா து கவசம் புரா யாவத் பூமண்டலம் தத்தே சசைலவனகானனம். தாவத் திஷ்டதி மேதின்யாம். தாவத் திஷ்டதி மேதின்யாம். தாவத் திஷ்டதி மேதின்யாம். சந்ததிः புத்திரபௌத்ரிகீ. சந்ததிः புத்திரபௌத்ரிகீ. சந்ததிः புத்திரபௌத்ரிகீ. தேஹாந்தே பரமம் ஸ்தானம். தேஹாந்தே பரமம் ஸ்தானம். தேஹாந்தே பரமம் ஸ்தானம். யத் சுரைரபி துர்லபம். யத் சுரைரபி துர்லபம். யத் சுரைரபி துர்லபம். அடுத்த வரியும் சேர்த்து சொல்லிடுறேன். பிராப்னோதி புருஷோ நித்யம். பிராப்னோதி புருஷோ நித்யம். பிராப்னோதி புருஷோ நித்யம். மகாமாயா பிரசாததः. மகாமாயா பிரசாததः. மகாமாயா பிரசாததः. தாவத் திஷ்டதி மேதின்யாம். தாவத் திஷ்டதி மேதின்யாம். தாவத் திஷ்டதி மேதின்யாம். சந்ததிः புத்திர பௌத்ரிகீ. சந்ததிः புத்திர பௌத்ரிகீ. சந்ததிः புத்திர பௌத்ரிகீ. தேஹாந்தே பரமம் ஸ்தானம். தேஹாந்தே பரமம் ஸ்தானம். தேஹாந்தே பரமம் ஸ்தானம். யத் சுரைரபி துர்லபம். யத் சுரைரபி துர்லபம். யத் சுரைரபி துர்லபம். பிராப்னோதி புருஷோ நித்யம். பிராப்னோதி புருஷோ நித்யம். பிராப்னோதி புருஷோ நித்யம். மகாமாயா பிரசாததः. மகாமாயா பிரசாததः. மகாமாயா பிரசாததः. தாவத் திஷ்டதி மேதின்யாம் சந்ததிः புத்திரபௌத்ரிகீ. தாவத் திஷ்டதி மேதின்யாம் சந்ததிः புத்திரபௌத்ரிகீ. தாவத் திஷ்டதி மேதின்யாம் சந்ததிः புத்திரபௌத்ரிகீ. தேஹாந்தே பரமம் ஸ்தானம் யத் சுரைரபி துர்லபம். தேஹாந்தே பரமம் ஸ்தானம் யத் சுரைரபி துர்லபம். தேஹாந்தே பரமம் ஸ்தானம் யத் சுரைரபி துர்லபம். பிராப்னோதி புருஷோ நித்யம் மகாமாயா பிரசாததः. பிராப்னோதி புருஷோ நித்யம் மகாமாயா பிரசாததः. பிராப்னோதி புருஷோ நித்யம் மகாமாயா பிரசாததः. தாவத் திஷ்டதி மேதின்யாம் சந்ததிः புத்திரபௌத்ரிகீ. தாவத் திஷ்டதி மேதின்யாம் சந்ததிः புத்திரபௌத்ரிகீ. தாவத் திஷ்டதி மேதின்யாம் சந்ததிः புத்திரபௌத்ரிகீ. தேஹாந்தே பரமம் ஸ்தானம் யத் சுரைரபி துர்லபம். தேஹாந்தே பரமம் ஸ்தானம் யத் சுரைரபி துர்லபம். தேஹாந்தே பரமம் ஸ்தானம். யத் சுரைரபி துர்லபம். பிராப்னோதி புருஷோ நித்யம் மகாமாயா பிரசாததः. பிராப்னோதி புருஷோ நித்யம் மகாமாயா பிரசாததः. பிராப்னோதி புருஷோ நித்யம் மகாமாயா பிரசாததः. தாவத் திஷ்டதி மேதின்யாம் சந்ததிः புத்திரபௌத்ரிகீ தேஹாந்தே பரமம் ஸ்தானம் யத் சுரைரபி துர்லபம் பிராப்னோதி புருஷோ நித்யம் மகாமாயா பிரசாததः. तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत् सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः. तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत् सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः. இந்த ஸ்லோகங்களை வரிசையா சொல்றேன். அந்தரிக்ஷச்சராகோராः டாகின்யश्च மகாபலாः கிரகபூதபிசாச்சாश्च யக்ஷகந்தர்வராக்ஷசாः பிரம்மராக்ஷசவேதாலாः கூஷ்மாண்டா பைரவாதயः நஷ்யந்தி தர்ஷனாத் தஸ்ய கவச்சே ஹிருதி சம்ஸ்திதே மானோன்னதிர்பவேத்ராஜ்ஞः தேஜோ விருத்திகரம் பரம் யசசா வர்ததே சோபி கீர்த்திமண்டிதபூதலே ஜபேத் சப்தசதீம் சண்டீம் கிருத்வா து கவசம் புரா யாவத் பூமண்டலம் தத்தே சசைலவனகானனம் தாவத் திஷ்டதி மேதின்யாம் சந்ததிः புத்திரபௌத்ரிகீ தேஹாந்தே பரமம் ஸ்தானம் யத் சுரைரபி துர்லபம் பிராப்னோதி புருஷோ நித்யம் மகாமாயா பிரசாததः. ஸ்வஸ்தி ஸ்ரீ வாராஹ புராணே ஹரிஹர பிரம்ம விரச்சிதம் ஸ்ரீதேவ்யாः கவசம் ஸ்ரீ ஜெகதம்பார்ப்பணமஸ்து.